स्वागतम् अत्र भवतां सर्वेषां ईपीजी पाठशालायाम्। अहं डॉक्टर सुधांशुभूषण पंडा अत्र श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठे धर्मशास्त्र विभागे सहायकाचार्य पदेन नियुक्तोऽस्मि। अत्र अस्माकं पाठ्यः भवति भाषा, संस्कृतिः, इतिहासश्च। अत्र बिन्दुद्वयमस्ति। धर्मपरम्परायां निहितानि तत्त्वानि, धर्मपरम्परा निहितेषु तत्त्वेषु धार्मिकानि तत्त्वानि। वस्तुतः भारतवर्षं धर्मनिरपेक्षं राष्ट्रं भवति। अस्मिन् देशे समग्रे विश्वे ये मानवाः वर्तन्ते तेषां धर्म एव प्रधान उपजीव्यः भवति। धर्मः यतो हि तेषां मुख्यः आधारविषयः भवति, तस्मात् ते धार्मिका इति उच्यन्ते। धर्मविषयविख्यापने यत्र परिवर्तितपरिस्थितिः भवति, तया परिस्थित्या सह ते मानवाः आत्मानं सम्मेल्य एव अग्रे सरन्ति। मानवस्य सम्पूर्णं जीवनं सुखाय प्रवर्तते। सुखञ्च प्राप्तुं सः बहुविधान् उपायान् करोति। यत्र इतरप्राणिनः परिवर्तितया परिस्थित्या सह आत्मानं सम्मेल्य नैव परिचालयन्ति, ते विनष्टाश्च भवन्ति, तत्रैव मनुष्यः धर्मद्वारा आत्मनः समुन्नतिं समुत्कर्षत्वं च साधयित्वा अग्रे सरति, आत्मोन्नतिं च विदधाति। अतः मानवस्य यः प्रमुखः विषयः भवति सः भवति धर्मः। धर्मेण सह आत्मानं सर्वदा अग्रे सारयितुं प्रयतते। उक्तञ्च अत्र पंचतन्त्रकारेण यत् आहारनिद्रा भयमैथुनञ्च सामान्यमेतत् पशुभिर्नराणां धर्मो हि तेषाम् अधिको विशेष धर्मेण हीनः पशुभिर्समानः। वस्तुतः धर्मः मानवम् इतरप्राणिभ्यः भिन्नं करोति। इतरप्राणिनः धर्मं विहाय यत्र आत्मनः समुन्नतिं कर्तुं नैव शक्नुवन्ति, तथैव मानवः आत्मोन्नतये तत्र सततप्रयत्नशीलः भवति इति धर्म एव मानवस्य श्रेष्ठः उपादेयवस्तु भवति। सम्प्रति कोऽयं धर्मः? धर्मः वस्तुतः पुरुषार्थो भवति। तत्र पुरुषशब्दस्य व्युत्पत्तिः पुः पुरं शरीरं च। पुरी शेते इति पुरुषः, अर्थात् यः अस्मिन् पुरे शरीरे सुप्तो भवति, प्रविशति, शरीरे अवस्थितो अस्ति, तं चैतन्यांशं जीवः पुरुष वा इति उच्यते। यद्यपि व्युत्पत्त्या अनया पुरुषशब्दस्य यौगिको अर्थः जीवनमात्रम् एव भवति, तथापि पुरुषो चाविस्तरात्मा, पुरुषो च मां धीराः, बह्व्यः सन्ति पुरः सृष्टास्तासां पौरुषेयी प्रिया पुरं पुरुषमात्मवान् इत्यादिभिः वचनैः योगरूढ्यनुसारं पुरुषशब्दस्य अर्थो भवति। पुरुषशब्दः वस्तुतः मनुष्यवाचको भवति। अर्थ्यते, प्रार्थ्यते सर्वै इति अर्थः। अनया व्युत्पत्त्याभिलषितं फलम् अर्थम् इति उच्यते। अपि च पुरुषाणाम् अर्थः पुरुषार्थः, अथवा पुरुषैः अर्थ्यते इति पुरुषार्थः। अनया व्युत्पत्त्या इष्यते, अर्थात् मानवः यत् फलम् इच्छति तस्य नाम पुरुषार्थः। वेद शास्त्र तदितर संपूर्ण संस्कृत वाङ्मयेषु चत्वारः पुरुषार्थाः सन्ति। तद् यथा धर्मः, अर्थः, कामः, मोक्षश्च। एतान् सम्पादयितुं सामर्थ्यं केवलं पुरुषे एव विद्यते। एतस्मात् कारणात् एते पुरुषार्थत्वेन अभिधीयन्ते। अस्मिन् संसारे धर्मः, अर्थः, कामः, मोक्षात्मकस्य चतुर्वर्गस्य प्राप्तिरेव मनुष्याणां सम्पूर्णचेष्टायां लक्ष्यं भवति। एतेषां पुरुषार्थानां प्राप्तिः क्रमशः उत्तरोत्तरं प्रचलति। यथा आदौ धर्मः, तदनन्तरम् अर्थः, कामः, मोक्षश्च।
धर्मस्वरूपं। साधारणतः धर्मस्य द्वे स्वरूपे स्तः, सिद्धं साध्यं च। यस्य सिद्ध्यर्थं कस्यापि क्रियायाः अपेक्षा न भवति तत् सिद्धधर्मरूपेण उच्यते। अस्य धर्मस्य सिद्धान्तानुसारं रामो विग्रहवान् धर्मः, कृत्स्नधर्मं सनातनम् इत्यादि प्रमाणपुरस्सरं च ब्रह्मैव सिद्धधर्मरूपो भवति। यतो हि सः पुरुषाणां प्रयत्नेन साध्यं न भवति, प्रत्युतः आदिकालादेव नित्यरूपेण विद्यते। अतएव धर्मः नित्यरूपः सिद्धरूपश्च। अनेनैव प्रमाणेन युक्तम् एतद् वक्तुं यत् सर्वो धर्मः ईश्वरस्य प्रतिरूपः, ईश्वरश्च सिद्धरूपः। अतः धर्मस्यास्य मुख्याधारो भवति सिद्धस्वरूपमस्य, यत् वस्तुतः शक्तिरूपेण प्रथते। अनया शक्त्या आकाशे सूर्यः भाति, चन्द्रमा प्रकाशते, ग्रहाः चलिताः भवन्ति, नक्षत्रादीनि विचरन्ति, ससागराधरा च तीरैव भाति। यथा उच्यते द्यौषचन्द्रार्कनक्षत्राखं दिशो भूर्महोदधि वासुदेवस्य वीर्येण विधृतानि महात्मनः इति। एतैः प्रमाणैः सिद्ध्यति यत् ईश्वर एव जगतः धारकः, अतः स एव जगतः मुख्याधारो। तेनैव धर्मः प्रतिष्ठापितः प्रख्यापितश्च भवति। अथ उच्यते श्रीमद्भगवद्गीतायां यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानम् अधर्मस्य तदात्मानं सृजाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय संभवामि युगे युगे इति। धर्मस्य साध्यरूपं सिद्धधर्मरूपस्य परमात्मनः प्राप्तये मनुष्यः मुख्यतः द्विविधेन उपायेन कार्यं करोति। साक्षात् परम्परानुरूपकं कार्यञ्च यत्तु प्रयत्नसाध्यं भवति, अपरञ्च शास्त्रोक्तं प्रवृत्तिनिवृत्तिरूपकं कर्म। अनेन प्रवृत्तिनिवृत्तिरूपकेण कर्मणा पुण्येन पुण्यापूर्वं पापेन च पापापूर्वं जायते। एतदेव साध्यधर्मपदेन उच्यते। सोऽयं साध्यधर्मः देश काल वर्ण आश्रय अधिकारिभेदैः भिद्यते। वस्तुतः धर्मेण उन्नतिः अधर्मेण च हानिः भवतीति वचनं सर्वजनग्राह्यं भवति। धर्मानुकूलेन यथोचिताचरणेन पुण्योत्पत्तिः भवति। तेनैव पुण्योत्पत्तिद्वारा न केवलं मानवः मानसिकशान्तिं प्राप्नोति, अपि च मानविकस्य धर्मस्य रक्षां भवति। यथा दरिद्राय दानं, स्त्रीणां रक्षा, पर्यावरणसंरक्षणम् इत्यादिः। अनेन आत्मोन्नतिरपि सम्भवति। अतः धर्मः धार्मिकपरम्परा वा मानवम् उन्नतये प्रेरयति। यथोक्तं भगवता शङ्कराचार्येण गीताभाष्ये जगतः स्थितिः कारणं प्राणिनां साक्षात् अभ्युदयनिःश्रेयसहेतुः यः स धर्मो ब्राह्मणादिभिर्वर्णिभिः आश्रमिभिश्च श्रेयोऽर्थिभिरनुष्ठीयमानः। अर्थात् धर्मेण एव अभ्युदयः भवति। धर्मस्तु अत्र यथोचितकर्म कर्तव्यबोधो वा। धर्मेण गमनम् ऊर्ध्वम् अधर्मेण च पतनम् इति निश्चितं भवति। भगवता मनुना यथोक्तम् अत्र धर्म एव हतो हन्ति धर्मो रक्षति रक्षितः तस्मात् धर्मो न हन्तव्यो मा नो धर्मो हतो अवधीति। अतः धारण पोषण क्षमता संपन्नोऽयं धर्मः मनुष्यस्य यथा उन्नतिं करोति तथैव सामाजिकमपि अभ्युन्नतिं विदधाति। भगवता मनुना उक्तं श्रुतिस्मृत्युदितं धर्मम् अनुतिष्ठन् हि मानवः इह कीर्तिम् अवाप्नोति प्रत्यचानुत्तमं सुखम् इति। सनातनपरम्परायां विश्वस्य मानवः परजन्मजन्मान्तरयोश्च विश्वासं कुर्वन्ति। तदर्थमेव इह लोके प्राचीनपरम्पराया अनुसारेण श्रुतिस्मृत्युपदेशानुसारञ्च कर्म कर्तुं प्रयतन्ते। तेन च इहलोके कीर्तिं परलोके च परमं सुखं नाम मोक्षम् एव ते प्राप्नुवन्ति इति दृढीयान् तेषां विश्वासः। तस्मात् धर्मस्य ज्ञानम् अपेक्षते।
अधर्मस्य च ज्ञानमपि धर्मश्चात्र प्रवृत्तिनिवृत्तिरूपश्चेति यथोच्यते कृष्णयज्ञना मीमांसा परिभाषायां वेदबोधित इष्ट साधनता को धर्मः वेदबोधित अनिष्ट साधनता को अधर्मः। मनुष्यः बहुभिः शास्त्रोक्त प्रमाणैः यद्यपि आत्मगतं ज्ञानं धर्माधर्मरूपं च ज्ञानं प्रमाणयितुं यतते तथापि वेद एव अन्ततो गत्वा सर्वेषां शास्त्राणां प्रमाणभूतो भवति। तेनैव वेदप्रमाणेन प्रमाणितस्य वेदानुमापकेन च उपदिष्टस्य धर्मशास्त्रस्य अपि च वेदांगानाम् उपदेशेन धर्मस्य धार्मिकपरम्परायाः ज्ञानं भवति इति शास्त्रसिद्धान्तः। यथा कथयति यास्कः साक्षात् कृतधर्माण ऋषयो बभुवुः ते अन्येभ्यो साक्षात् कृतधर्मस्य उपदेशेन मंत्रान् सम्प्रादुः उपदेशाय ग्लायन्तु अबरे बिल्व बिल्मग्रहणाय इयं ग्रन्थं समाम्नाशिषु वेदं च वेदांगानि च अतएव सदाचाराः उन्नतये कदाचारश्च अवनतेः कारणभूताः भवन्ति। तयोः सदाचार कदाचारयोः ज्ञानं यथा क्रमानुसारं श्रुति स्मृति सदाचार आत्मतुष्टिबलेन लब्धुं शक्यते। यथोक्तं मनुना वेदः स्मृतिः सदाचारः स्वस्य च प्रियमात्मनः एतत् चतुर्विधं प्राहुः साक्षात् धर्मस्य लक्षणम् इति। शास्त्रमेव श्रेयमार्गस्य द्रष्टा भवति। मनुष्येषु आत्मशक्त्या उत्तरोत्तर विकासो येन प्रकारेण भवेत् येन प्रकारेण च दुष्प्रयोगं न भवेत् येन च मानवः आध्यात्मिकीम् उन्नतिं प्राप्नुयात् स एव श्रेयमार्गो भवति। श्रेयमार्गे प्रवृत्त्यर्थं वेदादिशास्त्राणि अवतीर्णानि। अतएव धर्माधर्मज्ञान विषये वेदादिशास्त्राणि मुख्याधाररूपेण तिष्ठन्ति। श्रीमद्भागवते उच्यते पितृदेव मनुष्याणां वेदश्चक्षुस्तवेश्वरः श्रेयस्त्वनुपलब्धे अर्थे साध्य साधनयोरपि। अर्थात प्रत्यक्षादि प्रमाणैरज्ञातानां धर्म अधर्म मोक्षार्थानां ज्ञानेन सह कर्मणाम् अनुष्ठानम् एव भारतीय धार्मिक परंपरायाः मूलं भवति। अस्मिन्नेव क्रमे पुराण धर्मशास्त्र वेद वेदांग चिकित्साशास्त्रादीनि मानवजीवनं स्वेन उपदेशबलेन अग्रे सारयन्ति। अतः भारतीय धार्मिक परंपरायां प्रतिकूलतर्कस्य निरादरः सदैव भवति। यथोच्यते पुराणं मानवो धर्मः सांगो वेद चिकित्सकम् आज्ञासिद्धानि चत्वारि न हन्तव्यानि हेतुभिः। शास्त्रेणैव शतशतज्ञानस्य परिज्ञानं भवति। शास्त्रं वस्तुतः सम्पूर्णायाः धार्मिकपरम्परायाः प्रमुखम् उत्सं भवति। सत्कर्माचरणेन मनुष्यः इष्टं साधयति असत्कर्मणा च अनिष्टं प्राप्नोति। किं सत्कर्म किं च असत्कर्म शास्त्रमेव वक्ति। यथोक्तं शुक्राचार्येण भवतीष्टं सत्क्रिययानिष्टं तद्विपरीतया शास्त्रतः सदसत् ज्ञात्वा त्यक्त्वा सत् सत्यम् आचरेत्। शास्त्रेष्वपि बहूनि असाराणि अल्पसराणि सारतराणि साराणि सारतमानि च तत्त्वानि विद्यन्ते। तेषु केवलं सारतमानि अंशानि गृह्यन्ते न च असारादीनि। यथा बहुषु वस्तुषु सत्सु केवलं श्रेष्ठतमस्य ग्रहणं क्रियते तथैव अत्रापि केवलं सारतमस्य शास्त्रांशस्य ग्रहणं मानवकल्याणाय एव कर्तव्यम् इति सिद्धान्तः भवति शास्त्रकाराणाम्। उच्यते असारम् अल्पसारं च सारं सारतरं त्यजेत् भजेत् सारतमं शास्त्रे रत्नाकर इवामृतम् इति। धर्मे प्रमाणानि धर्मे वस्तुतः चत्वारि प्रमाणानि स्वीक्रियन्ते। तानि च वेद स्मृति सदाचार आत्मतुष्ट्यानि इति भगवान् मनुः अस्मिन् विषये उक्तम् इति अस्माभिः पूर्वम् आलोचितम्। भगवान् याज्ञवल्क्यः यद्यपि इदमेव वचनं स्वीकरोति तथापि सम्यक् संकल्पजः काम इत्यस्यापि स्वीकारं करोति। अस्यैव वचनस्य टीकायां विज्ञानेश्वरः
सम्यक् संकल्पजः काम इत्युक्ते मया भोजन व्यतिरेकेण जलं न पातव्यम् इति अथवा अन्यस्य कस्यापि विरोधं हानिं वा न कृत्वा क्रियमाणं कर्म धर्मपदवाच्यं भवति इति कथयति। भगवान् गौतमः देश जाति कुल धर्मश्चाम्नायि अविरुद्धाः प्रमाणानि इति उक्त्वा धर्मे एतेषां प्रामाण्यं स्वीकरोति। यद्वास्तु वेद एव धर्मस्य मुख्यं प्रमाणम् इति सर्वैः स्वीकृतं। वेद प्रमाणाधारिता परंपरा भारतस्य धार्मिकी परंपरा भवति। अस्मिन् विषये मनुगौतमौ सम्यक् कथयतः यथा वेदो अखिलो धर्ममूलं स्मृतिशीले च तद्विदाम् आचारश्चैव साधूनाम् आत्मनस्तुष्टिरेव च गौतमश्च ओम वेदो धर्ममूलम् इति। जगतः आधारो भवति धर्मः। भारतीय धार्मिक परंपरायां मनुष्यः अभ्युदय निःश्रेयस प्राप्तये प्रयत्नशीलो भवति। तस्यैव प्राप्तेः परमसाधनं भवति धर्मः। स च धर्मः विश्वस्य आधारः जगतः उन्नायकः। अतः वेदः कथयति धर्मो विश्वस्य जगतः प्रतिष्ठा। लोके धर्मिष्ठं प्रजा उपसर्पन्ति धर्मेण पापम् अपनुदति धर्मे सर्वं प्रतिष्ठितं तस्मात् धर्मं परमं वदन्ति। अर्थात संपूर्ण विश्वस्य आधारः केवलं धर्म एव। प्रजा स्वसंशयानां निवृत्त्यर्थं धार्मिकं प्रति गच्छति। धर्मेण एव पापात् निवृत्तिर्भवति। अतएव विश्वे श्रेष्ठतत्त्वरूपेण धर्मो विद्यते। अतएव चाणक्येन उक्तं धर्मेण धार्यते लोकः। प्रसंगेऽस्मिन् महाभारतस्य श्लोकोऽयं धर्मस्य धारण पालन पोषकत्वं च प्रतिपादयति। तद् यथा धारणात् धर्म इत्याहुः धर्मो धारयते प्रजाः यत् स्यात् धारण संयुक्तं स धर्म इति निश्चयः। अदृष्टविचारः एतावत् पर्यन्तं धर्मस्य अधर्मस्य च स्वरूपं विविच्य सम्प्रति धर्मः अधर्मश्च अदृष्टेन अपूर्वेण वा द्योत्यते इति विविच्यते। वस्तुतः येन कर्मणा अनिष्टफलं प्राप्यते तद् अधर्मजनकं भवति। शुभेन कर्मणा शोभनं फलं प्राप्यते। शोभनेन कर्मणा यद् उत्पद्यते तत् पुण्यं पुण्यापूर्वं पुण्यादृष्टं वा इति उच्यते। तत् पुण्यादृष्टं स्वर्गं प्रति नयति। स एव समस्तानां जनानां परमं लक्ष्यम्। येन कर्मणा अनिष्टम् उत्पद्यते तस्य अधर्मत्वम् इति अस्माभिः पूर्वं विचारितम्। अधर्मेण पापं पापापूर्वं पापादृष्टं वा जायते। अतः धर्माधर्मयोः विचारावसरे भारतीय धार्मिक परंपरायां पूर्वमीमांसाशास्त्रे च धर्माधर्मयोः अनुष्ठानद्वारा पापपुण्यरूपकम् अपूर्वं जायते इति सिद्धान्तो वर्तते। संसारे अस्मिन् मनुष्यः पूर्वजन्मार्जितकर्म अस्य जन्मनः सुखदुःखयोः कारणभूतम् इति विचारयति। तथैव अस्मिन् लोके येन प्रकारेण धर्मम् अधर्मं वा सञ्चिनोति परलोके स तस्य फलं प्राप्नोति इति भारतदेशस्य धार्मिक परंपरायां विश्वासः भवति। उच्यते भागवते येन यावान् यथा धर्मो अधर्मो वेद समीहितः स एव तत्फलं भुङ्क्ते तथा तावद् अमुत्र वै। अत्रापि समस्तानां भारतीयजनानां विश्वासः यत् ईश्वरः अपि धर्माधर्मानुसारेण फलं प्रददाति। यतो हि सः परमेश्वरः समभावसम्पन्नः निरपेक्षश्च। अर्थात् न्यायेन मार्गेण चलन् न कश्चित् व्यथते न च अन्यायेन चलतः सुखमस्ति। योगक्षेम साधको धर्मः। सामग्रिकरूपेण भारतीय धार्मिक परंपरायाम् अप्राप्तानाम् अर्थानां प्राप्तये प्राप्तस्य रक्षणाय प्रयतते मनुष्यः। भगवतः मनोरारभ्य कौटल्यपर्यन्तं सर्वे अस्यैव चर्चां कुर्वन्ति। अस्मिन्नेव प्रसंगे योगः क्षेमश्च महत्वपूर्णं स्थानं धारयतः। योगः अप्राप्तस्य प्रापणं, क्षेमः प्राप्तस्य रक्षणम् एव। लोकयात्रा साधनाय अनयोः योगक्षेमयोः परिचर्यां कुर्वन्ति भारतीयाः आस्तिकजनाः। यथोच्यते मनुना अलब्धं चैव लिप्सेत लब्धं रक्षेत प्रयत्नतः रक्षितं वर्धयेच्चैव वृद्धं पात्रेषु निक्षिपेत। पुनश्च कौटल्यमतानुसारं
आन्मुखिकत्रयवार्तानां योगक्षेम साधनो दण्डः इति। विशेषतः राजधर्मे राजा राजशासनकाले अस्यैव धर्मस्य परिपालनं नूनमेव कुर्यात्, येन खलु राजधर्मस्य संस्थापनं सम्यक् स्यात्। इममेव मतं लक्ष्यीकृत्य महाभारतकारः कृष्णद्वैपायनः प्रतिपादयति यत् सधर्मो विनिपातेभ्यो यस्मात् संधारयेत् नरं धत्ते चाभ्युदयोत्थाने निरपाय सुखोदये इति। अर्थात योगक्षेमो भारतवर्षस्य धार्मिक परंपरायां निर्विवादो भवतः। अनेन योगक्षेम माध्यमेन भारतीय धार्मिक परंपरा परिपुष्टा जाता। आत्मोन्नतेः इच्छा मनुष्यस्य स्वाभाविकी भवति। इमामेव इच्छां सफलीकर्तुं धर्मस्य प्रेरणा दर्शनेष्वपि दत्ता वर्तते। यथा यतो अभ्युदय निःश्रेयस सिद्धिः इति वैशेषिकदर्शने चोदनालक्षणो अर्थो धर्मश्च पूर्वमीमांसा दर्शने इति। धर्मः आत्मगुणं द्योतयति। अयमेव धर्मः आत्मगुणमपि द्योतयति। आत्मगुणसंवर्धनाय भारतीय धार्मिक परंपरायाम् उपदेशो दत्तो वर्तते। ते च आत्मगुणाः गौतमेन उक्ताः सन्ति, यान् वयम् अग्रिमे पाठे विचारयिष्यामः। वस्तुतः कर्मजन्यो अभ्युदय निःश्रेयस हेतुरपूर्वाख्य आत्मगुणो धर्मो भवति। अर्थात कर्मणि वसन् लोकः स्ववर्णाश्रमधर्मस्य परिपालनेन परमां गतिं प्राप्नोति। स्वयं स्वधर्मपदेनापि उच्यते। स्वधर्मश्च स्वर्गाय अनन्ताय एव भवति। अतः प्राचीनकालादपि अस्मिन् देशे स्वधर्मस्य चर्चा दृश्यते। अर्थशास्त्रकारेण कौटल्येन स्वधर्मस्य स्थापनायै राजानमपि आदिशति। तन्मतानुसारं तस्य अतिक्रमे लोकः संकरादुच्छिद्येत। अपि च सः कथयति, तस्मात् स्वधर्मं भूतानां राजा न व्यभिचारयेत्, स्वधर्मं सन्दधानो हि प्रेत्यचेह च नन्दति। अपि च व्यवस्थितार्यमर्यादः कृतवर्णाश्रमस्थितिः त्रया हि रक्षितो लोकः प्रसीदति न सिदति। अयं स्वधर्मः विहितकर्मजन्यः न च अविहितकर्मजन्यो भवति। विहितेन वै कर्मणा अस्माकं देशस्य धार्मिक परंपरा प्रचलति, न च अभिहितेन कर्मणा। अभिहितानि शास्त्रविरुद्धानि कर्माणि धर्मविपरीतानि, प्राणिहिंसा, असत्यभाषणचौर्यादीनि भवन्ति। धर्मश्च दशविधः धर्मविषयः इति मनुः कथयति। यथा धृतिक्षमा दमो स्थेयं शौचम् इन्द्रियनिग्रहः धीर्विद्या सत्यमक्रोधः दशकं धर्मलक्षणमिति। अस्मिन्नेव प्रकरणे येन कर्मणा अन्यस्य समाजस्य च अहितं न भवति, अपरस्य च विरोधो न भवति, स एव वस्तुतः अस्माकं देशस्य धर्मः। तत्रैव देशस्य धार्मिक परंपरा प्रतिष्ठिता वर्तते। महाभारतकारेण व्यासदेवेन यथोक्तं, धर्मो यो बाधते धर्मं न स धर्मः कुधर्मस्तत् अविरोधात्तु यो धर्मः स धर्म सत्यविक्रमः इति। आर्याणां चरणमेव धार्मिक परंपरा। सदाचारनिष्ठः पुरुषः आर्य इति पदेन अभिधीयते। प्रकृताचरणशीलः पुनः आर्य इति भवति। प्रकृतश्च वेदविहितः स्मृतिप्रतिपादितश्च सदाचारचरितः उदारचरितः शान्तचित्तोऽपि आर्यपदेन योज्यते। पुनश्च न्यायपथावलम्बी सततकर्मानुष्ठाता एव आर्य इति शास्त्रसिद्धान्त उच्यते। कर्तव्यम् आचरन् कामम् अकर्तव्यम् अनाचरन् तिष्ठति प्रकृताचारे सतु आर्य इति स्मृतः इति। आर्याणां यदि श्रेष्ठत्वम् इति स्मृतिकाराः कथयन्ति, तर्हि तेषामेव आचरणम् अपि धर्मपदवाच्यः भवति। तमेव धर्मम् अन्ये अपि स्वीकुर्वन्ति। सैव परंपरा अस्माकं देशे अनन्तकालात् विराजते। यथा श्रीमद्भगवद्गीतायाम् उच्यते, यद् यदाचरति श्रेष्ठः तत्तद् एवोत्तरजनः स यत् प्रमाणं कुरुते लोकास्तदनुवर्तते। वस्तुतः वृत्तानुसारमेव आर्यः अनार्यः वा भवति जनः, न तु धनेन नापि विद्यया। तपश्चर्यया पात्रता सिद्ध्यति, न तु विद्यया केवलया। उच्यते याज्ञवल्क्येन,
न विद्यया केवलया तपसा वापि पात्रता यत्र वृत्तैमे चोभे तद्धि पात्रं प्रकीर्तितम् इति। आर्यः सुआचरणशीलः भवति। धार्मिकपरम्परायां भारतवर्षे आचारस्य महत्त्वपूर्णं स्थानं वर्तते। यथा उच्यते महाभारते, आचारहीनं न पुनन्ति वेदाः यद्यप्यधीताः खलु षड्भिरङ्गैः छन्दांसि येनं मृत्युकाले त्यजन्ति नीडं शकुन्ता इव जातपक्षः। अपि च सर्वलक्षणहीनोऽपि यः सदाचारवान् नरः श्रद्दधानोऽनसूयश्च शतं वर्षाणि जीवतीति मनुः कथयति। आचारेण वस्तुतः को लाभो भवति इति वक्तुं भगवान् मनुः उपक्रमते यत् आचाराल्लभते ह्यायुः आचारादीप्सितः प्रजाः आचारात् धनमक्षयम् आचारो हन्त्यलक्षणम्। पुनश्च आचारः परमो धर्मः श्रुत्युक्तः स्मार्त एव च तस्मादस्मिन् सदा युक्तो नित्यं स्यादात्मवान् द्विजः इति। अतः आर्याणामेव आचरणं वस्तुतः अस्माकं भारतदेशस्य धार्मिकी परम्परा भवति। अस्मिन् पाठे अस्माभिः चत्वारः पुरुषार्थाः सन्ति इति विवेचिताः। ते च पुरुषार्थाः धर्मार्थकाममोक्षरूपाः भवन्ति। तेषु पुरुषार्थेषु धर्मस्य प्रामुख्यं वर्तते। धर्मः द्विविधः, साध्यरूपः सिद्धरूपश्चेति। साध्यरूपस्य धर्मस्य विचारम् अस्मिन् पाठे अस्माभिः साध्यरूपस्य धर्मस्य विचारः अस्मिन् पाठे अस्माभिः विहितः। सिद्धरूपस्य धर्मस्यापि विचारः विहितः। साध्यरूपस्य सिद्धरूपस्य च धर्मस्य विचारावसरे अस्माभिः अदृष्टस्य विचारः अपि कृतः। वस्तुतः धर्मस्य बहुविधाः स्वरूपाः सन्ति। तेषां स्वरूपाणां विचारः शास्त्रकाराणां मतानुसारम् अस्माभिः कृतं। शास्त्रं वस्तुतः अस्माकं नियामकं भवति। तत्शास्त्रानुसारेण एव धर्मस्य विचारः विधीयते। धर्मः मनुष्यस्य चरमोत्कर्षे परमावश्यकः भवति। धार्मिकपरम्परा अस्माकं देशस्य धर्मस्य पर्यवसितः भवति। अतः धार्मिकपरम्पराम् इमां गृहीत्वा भारतदेशे धर्मस्य बहुविधाः चर्चा बहवः विचाराः विद्यन्ते।